ओम अग्ने विश्वमेका देवै रूर्नावन्तं प्रथमस्सीरा योनिं कुलायिनं ऋतवन्तकं सवित्रे यज्ञन्मया यजमानाय साधु यो वैतां ब्रह्मणो वेद अमृतेना कृताम्बुरें तस्मै ब्रह्मज आयुकीर्तिं प्रजां ददुः ब्रह्मग्रन्थि मुहूर्तस्सुमुहूर्तो अस्तु इति सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद समूपिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलो पुरुष एवेदकं सर्वः यद्भूतं यत्समव्युः देवास्य महिमा अतो ध्याया पुष्पपूर्णः నేను ఒక్కసారి పోయి ప్రశాంతం వెళ్ళి కూర్చున్నారా నేను చూడండి 3 సార్లు అయితే మొత్తం అయిపోయింది కూడా ఏంటి सप्तास्य संदल्यः सप्तसमिदकृताः देवायत्यग्नं मन्वानाः अभद्रं पुरुषं पशुं त्वं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमश्रुतः तेन देवा ऐजन्त राज्याऋषयक्षये तस्माद्यज्ञाः सर्वतः संवृतं कुशलाज्यो पशुस्तागुश्चक्रे वायुव्यानम् आरण्यानि ग्राम्याश्चये तस्माद्यज्ञाः सर्वतः संभूतं कुशलाज्यो पशुस्तागुश्चक्रे वायुव्यानम् आरण्यानि ग्राम्याश्चये तस्माद्यज्ञाः सर्वतः सामान्य जग्निरे चन्दागुंसि जग्निरे तस्मात् यदुस्तस्माय जायत तस्मादस्वा अजायत एके चोपजाततः गावोह जग्निरे तस्मात् जाता अजावयः यत्पुरुषं यदसुः कथिताव्यकल्पयन् मुखं किमस्य कौ बाहु काभूरुपादा उच्छेदे ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यक्षुतः गुरु तदस्य यद्वैश्यः पद्व्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीत् अन्तरिक्षं शीष्णो जो संवर्तत पद्भ्यां भूमिस्तोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेकं पुरुषं महान्नो आदित्यवर्णं तमस्तकारे सर्वाणि रूपाणि विचित्य धीरः धाता पुरस्तात् जमुदाज्जहार चक्रप्रविद्वान् प्रतिदशदस्रः तमेवं विद्वान् अमृतेः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाकुं महिमानश्चिदन्ते यत्र पूर्वे साध्याः सन्तु देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तदङ्गत्वेन अष्टोत्तरशतनामावलीतं పూజాంచ కరిష్యే. ఇప్పుడు ఏం చేస్తారంటే ఇప్పుడు మీరు పూరంతా వాడుకోండి.
పాడుకోండి.